पितरो न वदन्तु। ॐ शान्ति शान्ति शान्तिः। यज्ञनारायण भगवान् की जय। भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। नारिकेलफलनैवेद्यं निवेदयामि याः फलनी पुष्पाया च पुष्पिणे। प्रचोदास्तानो मुञ्चन्त्वगुहः नारिकेलफल। ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा। नारिकेल महानैवेद्यं निवेदयामि। नारिकेलफलनैवेद्यानुदृतादुर्प्रियां प्राणाय सुमानाय सुज्ञानाय सुधानाय सुमानाय सुब्रह्मणे नमः। मध्ये मध्ये पाणीं समर्पयामि। हस्तो प्रातः प्रक्षालनं समर्पयामि। हस्तप्रातः प्रक्षाल्यानन्तरं वृद्धा आचमनीयं समर्पयामि। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते।